జయ జయ శ్రీ సుదర్శన. ఇది శరణాగతి దీపిక పారాయణం. శ్రీమాన్ వెంకటనాథార్య కవితార్కిక కేసరి వేదాంతాచార్యవర్యో మే సన్నిధత్తాం సదా హృది. పద్మాపతే స్తుతిపదేన విపచ్యమానం పశ్యంత్విహ ప్రపదన ప్రవణా మహాంతః. మద్వాక్య సంవలితమప్యజగత్స్వభావం మాన్యం యతీశ్వర మహానస సంప్రదాయం. పద్మాపతే స్తుతిపదేన విపచ్యమానం పశ్యంత్విహ ప్రపదన ప్రవణా మహాంతః. మద్వాక్య సంవలితమప్యజగత్స్వభావం మాన్యం యతీశ్వర మహానస సంప్రదాయం. నిత్యం శ్రియా వసుధయా చ నిషేవ్యమాణం నిర్వ్యాజ నిర్భరదయా భరితం విభాతి. వేదాంత వేద్యం ఇహ వేగవతీ సమీపే దీపప్రకాశ ఇతి దైవతం అద్వితీయం. దీపస్త్వమేవ జగతాం దయితా రుచిస్తే దీర్ఘం తమః ప్రతినివర్త్యమిదం యువాభ్యాం. స్తవ్యం స్తవ ప్రియమతః శరణోక్తివశ్యం స్తోతుం భవంతం అభిలష్యతి జంతురేషః. పద్మాకరాదుపగతా పరిషస్వజే త్వాం వేగాసరిద్విహరణా కలశాబ్ధికన్యా. ఆహుస్తదా ప్రభృతి దీప సమావభాసం ఆజానతో మరకత ప్రతిమం వపుస్తే. స్వామిన్ గభీర సుభగం శ్రమహారి పుంసాం మాధుర్యరమ్యమనఘం మణిభంగ దృశ్యం. వేగాంతరే వితనుతే ప్రతిబింబ శోభాం లక్ష్మీ సరసరసిజాశ్రయమంగకం తే. ఆవిశ్య ధారయసి విశ్వమముష్యయంతా శేషీ శ్రియః పతిరశేష తనుర్నిదానం. ఇత్యాది లక్షణగణైః పురుషోత్తమం త్వాం జానాతి యో జగతి సర్వవిదేశగీతః. విశ్వం శుభాశ్రయవదీశ వపుస్త్వదీయం సర్వా గిరస్త్వయి పతంతి తతోసి సర్వః. సర్వే చ వేద విధయస్త్వదనుగ్రహార్థాః సర్వాధికస్త్వమితి తత్వవిదస్తదాహుః. జ్ఞానం బలం నియమన క్షమతాథ వీర్యం శక్తిశ్చ తేజ ఇతి తే గుణషట్కమాద్యం. సర్వాతిశాయిని హిమోపవనేష యస్మిన్ అంతర్గతో జగదివ త్వయి సద్గుణౌఘః. దీపావభాస దయయా విధిపూర్వమేతతే విశ్వం విధాయ నిగమానపి దత్తవంతం. శిష్యాయితా శరణయంతి ముముక్షవస్త్వాం ఆద్యం గురుం గురు పరంపరయాధిగమ్యం. సత్తాస్థితి ప్రయతన ప్రముఖైరుపాత్తం స్వార్థం సదైవ భవతా స్వయమేవ విశ్వం. దీపప్రకాశ తదిహ త్వదవాప్తయే త్వాం అవ్యాజసిద్ధమనపాయముపాయమాహుః. భోగ్యం ముకుంద గుణభేదమచేతనేషు భోక్తృత్వమాత్మని నివేశ్య నిజేచ్ఛయైవ. పాంచాలికాశు కవిభూషణ భోగదాయీ సమ్రాడివాత్మసమయా సహమోదసే త్వం. త్వాం మాతరం చ పితరం సహజం నివాసం సంతః సమేత్య శరణం సుహృదం గతిం చ. నిస్సీమ నిత్య నిరవద్య సుఖ ప్రకాశం దీప ప్రకాశ సవిభూతి గుణం విశంతి. జంతోరముష్య జననే విధి శంభు దృష్టౌ రాగాదినేవ రజసా తమసా చ యోగః. ద్వైపాయన ప్రభృతయస్త్వదవేక్షితానాం సత్వం విముక్తి నియతం భవతీత్యుషంతి.
कर्मस्वनादिविषमेषु समोदयालुः स्वेनैव क्लिप्तमपदेशमवेक्ष्यमाणः स्वप्राप्तये तनुभृतां त्वरसे मुकुन्द स्वाभाविकं तव सुहृत्वमिदं गृह्णन्ति निद्रायितान् निगमवर्त्मनि चारुदर्शी प्रस्थानशक्तिरहितान् प्रतिबोध्य जन्तून् जीर्णस्तनन्धय जडान्धमुखानि वास्मान् नेतुं मुकुन्द यतसे दयया सह त्वम् भक्तिः प्रपत्तिरथवा भगवन्तदुक्तिः तन्निष्ठ संशय इतीव विकल्प्यमानम् यं कञ्चिदेकमुपपादयता त्वयैव त्रातास्तरन्त्यवसरे भविनो भवाब्धिम् नानाविधैरकपटैरजहत्स्वभावैः अप्राकृतैर्निजविहारवशेन सिद्धैः आत्मीयरक्षणविपक्षविनाशनार्थैः संस्थापयस्य नघजन्मभिराद्यधर्मम् निम्नोन्नतानि निखिलानि पदानि गाढं मज्जन्ति ते महिमसागरशीकरेषु नीरन्ध्रमाश्रयसि नीचजनान् तथापि शीलेन हन्त शिशिरोपवनेश्वरत्वम् काशीवृकान्धकशरासनबाणगङ्गा सम्भूतिनाम कृतिसंवदनाद्युदन्तैः स्वोक्त्यम्बरीषभयशापमुखैश्च शम्भुं त्वन्निघ्नमीक्षितवतामिह कः शरण्यः क्वासौ विभुः क्व वयमित्युपसत्ति भीतान् जन्तून् क्षणात् त्वदनुवृत्तिषु योग्ययन्ति सम्प्राप्त सद्गुरुतनोः समये दयालोः आत्मावधिर्भवति संस्कृतधीः क्षणं ते योग्यं यमैश्च नियमैश्च विधाय चित्तम् सन्तोजितासनतया स्ववशा सुवर्गाः प्रत्याहृतेन्द्रियगणास्थिरधारणास्त्वां ध्यात्वा समाधियुगलेन विलोकयन्ति पद्माभिरामवदने क्षणपाणिपादं दिव्यायुधाभरणमाल्यविलेपनं त्वां योगेन नाथ शुभमाश्रयमात्मवन्तः सालम्बनेन परिचिन्त्य नयान्ति तृप्तिम् मानातिलङ्घि सुखबोधमहाम्बुराशो मग्नास्त्रिसीमरहिते भवतः स्वरूपे तापत्रयेण विहतिं न भजन्ति सन्तः संसारघर्मजनितेन समाधिमन्तः धीसंस्कृतान् विदधताम् इह कर्मभेदान् शुद्धं जिते मनसि चिन्तयतां स्वमेकम् त्वत्कर्मसक्तमनसामपि चापरेषां सूते फलान्यभिमतानि भवान् प्रसन्नः उद्बाहुभावमपहाय यथैव खर्वः प्रांशुं फलार्थमभियाचति योगी चिन्त्य एवं सुदुष्करमुपाय गणं विहाय स्थाने निवेशयति तस्य विचक्षणस्त्वां नित्यालसार्हमभयं निरपेक्षमन्यैः विश्वाधिकारमखिलाभिमतप्रसूतिं शिक्षाविशेषसुभगं व्यवसाय सिद्धाः सत्कुर्वते त्वयि मुकुन्द षडङ्गयोगम् त्वत्प्रातिकूल्य विमुखा स्फुरदानुकूल्याः कृत्वा पुनः कृपणतां विगतातिशङ्काः स्वामिन् भव स्वयमुपाय इतीरयन्तः त्वय्यर्पयन्ति निजभारमपारशक्तौ अर्थान्तरेषु विमुखान् अधिकारहानेः श्रद्धाधनान् त्वदनुभूति विलम्ब भीतान् दीपप्रकाशलभसे सुचिरात्कृतीव न्यस्तात्मनस्तव पदे निभृतान् प्रपन्नान् मन्त्रैरनुश्रवमुखेष्वधिगम्यमानैः स्वाधिक्रियासमुचितैर्यदि वान्यवाक्यैः नाथ त्वदीयचरणौ शरणं गतानां नैवायुतायुतकलाप्यपरैरवाप्य दत्ताः प्रजाजनकवत्तव देशिकेन्द्रैः पत्याभिनन्द्य भवता परिणीयमानाः मध्ये सतां महितभोगविशेषसिद्ध्यै
माङ्गल्यसूत्रमिव बिभ्रति किङ्करत्वम् दिव्ये पते नियतकिङ्करताधिराज्यं दातुं त्वदीयदयया विहिताभिषेकाः आदेहपातमनघाः परिचर्यया ते युञ्जानचिन्त्य युवराजपदं भजन्ति त्वां पाञ्चरात्रिकनयेन पृथग्विधेन वैखानसेन च पथा नियताधिकाराः संज्ञा विशेषनियमेन समर्चयन्तः प्रीत्या नयन्ति फलवन्ति दिनानि धन्याः वर्णाश्रमादिनियतक्रमसूत्रबद्धा भक्त्या यथार्घविनिवेशितपत्रपुष्पा मालेवकालविहिता हृदयङ्गमा त्वाम् आमोदयत्यनुपरागधियां सपर्या ब्रह्मा गिरीश इतरेऽप्यमराय येते निर्धूयतान् निरयतुल्यफलप्रसूतीन् प्राप्तुं तवैव पदपद्मयुगं प्रतीताः पातिव्रतीं त्वयि वहन्ति परावरज्ञाः नाथ त्वदिष्टविनियोगविशेषसिद्धं शेषत्वसारमनपेक्ष्य निजं गुणज्ञाः भक्तेषु ते वरगुणार्णवपारतन्त्र्यात् दास्यं भजन्ति विपणिव्यवहारयोग्यम् सद्भिस्त्वदेकशरणैर्नियतं सनाथाः सर्पादिवत्त्वदपराधिषु दूरयाताः धीरास्तृणीकृतविरिञ्च पुरन्दराद्याः कालं क्षिपन्ति भगवन् करणैरवन्ध्यैः वागादिकं मनसि तत्पवने सजीवे भूतेष्वयं पुनरसौ त्वयि तैः समेति साधारणोत्क्रमणकर्म समाश्रितानां यन्त्रा मुकुन्द भवतैव यथा यमादेः सव्यान्ययोरयनयोर्निशिवासरे वा सङ्कल्पितायुरवधीन् सपदि प्रपन्नान् हार्दस्वयं निजपदे विनिवेशयिष्यन् नाडीं प्रवेशयसि नाथ शताधिकां त्वम् अर्चिर्दिनं विशदपक्ष उदक्प्रयाणं संवत्सरो मरुदशीतकरस्य शाङ्कः सौदामनीजलपतिर्बलचित्प्रजेशः इत्यातिवाहिकसखो नयसि स्वकीयान् त्वच्छेषवृत्त्यनुगुणैर्महितैर्गुणौघैः आविर्भवत्ययुतसिद्धनिजस्वरूपे त्वल्लक्षणेषु नियतेष्वपि भोगमात्रे साम्यं भजन्ति परमं भवता विमुक्ताः इत्थं त्वदेकशरणैरनघैरवाप्ये त्वत्किङ्करत्वविभवे स्पृहया पराध्यन् आत्मा ममेति भगवन् भवतैव गीताः वाचो निरीक्ष्य भरणीय इह त्वयाहम् पद्मामही प्रभृतिभिः परिभुक्तभूम्नः काहानिरत्र मयि भोक्तरिते भवित्री दुष्येत्किमङ्घ्रितटिनी तव देव सेव्या दुर्वारतर्षचपलेन शुनावलीढा तत्त्वानि नाथ विविधान्यभिसञ्जिघृक्षोः संसारनाट्यरसिकस्य तवास्तु तृप्त्यै प्रत्यक्पराङ्मुखमते रसमीक्ष्य कर्तुः प्राचीनसज्जन विडम्बन भूमिका मे कर्तव्यमित्यनुकलं कलयाम्यकृत्यं स्वामिन्न कृत्यमिति कृत्यमपि त्यजामि अन्यद्व्यतिक्रमण जातमनन्तमर्थस्थाने दया भवतु ते मयि सार्वभौमी यं पूर्वमाश्रितजनेषु भवान्यथावते धर्मं परं प्रणिजगौ स्वयमादृशंस्यम् संस्मारितस्त्वमसि तस्य शरण्यभावात् नाथ त्वदात्तसमयाननुमादृशार्थम् त्राणं भवेति सकृदुक्तिसमुद्यतानां तैस्तैरसह्यवृजिनैरुदरं भरिस्ते सत्यापिता शतमखात्मज शङ्करादौ नाथ क्षमा न खलु जन्तुषु मद्विवर्जम् कर्मादिषु त्रिषु कथां कथमप्यजानन् कामादिमे दुरतया कलुषप्रवृत्तिः साकेतसम्भव चराचर जन्तुनीत्या वीक्ष्यः प्रभो विषयवासितयाप्यहं ते
ब्रह्माण्डलक्षशतकोटिगणानन्तान् एकक्षणे विपरिवर्त्य विलज्जमानान् मत्पापराशिमथने मधुदर्पहन्त्रीं शक्तिं नियुङ्क्ष्व शरणागतवत्सलत्वम् आस्तां प्रपत्तिरिह देशिकसाक्षिका मे सिद्धा तदुक्तिरनघा त्वदवेक्षितार्था न्यस्तस्य पूर्वनिपुणैस्त्वयि नन्विदानीं पूर्णे मुकुन्द पुनरुक्त उपाय एषः यद्वा मदर्थपरिचिन्तनयातबालं संज्ञां प्रपन्न इति साहसिको बिभर्मि एवं स्थिते त्वदपवादनिवृत्तये मां पात्रीकुरुष्व भगवन् भवतः कृपायाः त्यागे गुणेश शरणागत संज्ञिनो मे स्त्यानागसोऽपि सहसैव परिग्रहे वा किं नाम कुत्र भवतीति कृपादिभिस्ते गूढं निरूपय गुणेतरतारतम्यम् स्वामी दयाजलनिधिर्मधुरः क्षमावान् शीलाधिकश्रितवशः शुचिरत्युदारः एतानिहातुमनघो न किलार्हसि त्वं विख्यातिमन्ति बिरुदानि मया सहैव वेलाधनञ्जयर्थादिषु वाचिकैः स्वैः आघोषिताम् अखिलजन्तु शरण्यतां ते जानन् दशाननशतादधिकागसोऽपि पश्यामि दत्तमभयं स्वकृते त्वया मे रक्ष्यस्त्वया तव भरोऽस्म्यहमित्यपूर्वान् वर्णानिमान् हृदयान् अपि वाचयित्वा मद्दोषनिर्जितगुणो महिषी समक्षं मा भूस्त्वदन्य इव मोघपरिश्रमस्त्वम् मुख्यं च यत्प्रपदनं स्वयमेव साध्यं दातव्यमीश कृपया तदपि त्वयैव तन्मे भवच्चरणसङ्गवतीमवस्थां पश्यन्नुपायफलयोरुचितं विधेयाः अल्पास्थिरैरसुखजैरसुखावसानैः दुःखान्वितैरनुचितैरभिमानमूलैः प्रत्यक्परागनुभवैः परिघूर्णितं मां त्वय्येव नाथ चरितार्थय निर्विविक्षुम् तत्त्वावबोधशमितप्रतिकूलवृत्तिं कैङ्कर्यलब्धकरणत्रयसामरस्यं कृत्वा त्वदन्यविमुखं कृपया स्वयं मां स्फातिं दृशोः प्रतिलभस्व जगज्जनन्याः इत्थं स्तुतिप्रभृतयो यदि सम्मता स्युः यद्वापराधपदवीष्वभिसंविशन्ति स्तोकानुकूल्यकणिका वशवर्तिनस्ते प्रीतिक्षमा प्रसरयोरहमस्मि लक्ष्यम् इत्थं स्तुतिप्रभृतयो यदि सम्मता स्युः यद्वापराधपदवीष्वभिसंविशन्ति स्तोकानुकूल्यकणिका वशवर्तिनस्ते प्रीतिक्षमा प्रसरयोरहमस्मि लक्ष्यम् स्नेहोपपन्नविषयस्वदशा विशेषात् भूयस्तमिश्रशमनीं भुवि वेङ्कटेशः दिव्यां स्तुतिं निरमिमीत सतां नियोगात् दीपप्रकाश शरणागति दीपिकाख्याम् स्नेहोपपन्नविषयस्वदशा विशेषात् भूयस्तमिश्रशमनीं भुवि वेङ्कटेशः दिव्यां स्तुतिं निरमिमीत सतां नियोगात् दीपप्रकाश शरणागति दीपिकाख्याम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादित्विपशिरोभङ्ग पञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यः चिरं विजयतां भुवि श्रीमते निगमान्तमहादेशिकाय नमः।